आसत्येन रजसा वर्तमानो निवेशयन्नमृतन्मत्यञ्च हिरण्य एन स वितारथेन देवो यातिभुवना विपश्यन् अग्निं धोतुं होतारं विश्ववेदसम् अस्य यज्ञस्य सुकृतम् यशाईशे पशुपति पशूना चतुष्पत छिपद निष्क्रीय यग मेतुराय स्पोषा जमान से सन्त ओं अतिदेवता प्रत्यताता संहिताय आदि नम धूरमस्मच्छत्रपोयन्तु भीता कृणुतां तद्विशाके तन्नो देवा अनुमदन्तु पश्चात् पश्चात्पुरस्तादभयन्नो अस्तु नक्षत्राणामधिपत्नीविशाकीम् श्रेष्ठाविन्द्राग्निभुवनस्य गोपौ विशोच शत्रूनपपादमानो अपक्षुदन्नुदता भरातिं नक्षत्रदेवता इन्द्राग्ने नमः ॐ आनो नो विश्वताः